शुक्लांबरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। नारायणं नमस्कृत्य नरं चैव नरोत्तमं देवीं सरस्वतीं व्यासं ततो जयमुदीरयेत्। गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुः साक्षात् परं ब्रह्म तस्मै श्रीगुरवे नमः। ओम सरल संस्कृत गीताश्रवणाय सर्वेषां स्वागतम्। एतावत्पर्यन्तं 17 अध्यायाः समाप्ताः। गीताध्ययने 17 अध्यायाः समाप्ताः। इदानीम् 18 अध्यायः इदानीम् अस्माभिः पठनीयः। 18 अध्यायः इत्युक्ते अत्यन्तं बृहन् अध्यायः। बृहन् इत्युक्ते बिगेस्ट् लार्जेस्ट् बृहत्तमः अध्यायः इति वक्तुं शक्नुमः। द्वितीयाध्याये प्रायः 270 श्लोकाः दृष्टाः अस्माभिः। 270 इत्युक्ते 72 श्लोकाः तत्र द्वितीयाध्याये दृष्टाः। ततोपि बृहन् अयम् अध्यायः अर्थात् 870 श्लोकाः अत्र सन्ति। 870 इत्युक्ते 78 श्लोकाः अस्मिन् अध्याये सन्ति। शनैः अग्रे गमिष्यामः। परन्तु इदानीम् 18 अध्यायः इत्युक्ते अन्तिमः अध्यायः। एतावत्पर्यन्तं भगवद्गीतायां यानि ये विषयाः उक्ताः तेषां सर्वेषामपि उपसंहारः श्रीकृष्णः अपि करोति। एवमेव अत्र अस्य अध्यायस्य प्रणाली वर्तते। अत्र अस्य अध्यायस्य नाम किम् इत्युक्ते मोक्षसन्न्यासयोगः इति। मोक्षसन्न्यासयोगः, मोक्षार्थः सन्न्यासः इति। मोक्षसन्न्यासः इत्युक्ते मोक्षः सन्न्यासः इति न, मोक्षार्थः सन्न्यासः। मोक्षार्थं यः कश्चित् सन्न्यासाश्रमं स्वीकरोति अथवा सन्न्यासं कीदृशसन्न्यासः इति अस्माभिः इदानीं द्रष्टव्यः। कीदृशसन्न्यासः उपयुक्तः। अर्जुनस्य प्रश्नः कः? आरम्भे अर्जुनस्य प्रश्नः कः? प्रश्नानुरूपं प्रतिवचनं देयं खलु। प्रश्नानुरूपं प्रतिवचनं देयम्। अर्जुनस्य शङ्का धर्मविषये आसीत्। अर्जुनस्य शङ्का कस्मिन् विषये? मम पुरतः मम बान्धवाः सर्वे इदानीम् अत्र युद्धार्थम् उपस्थिताः। इदानीं यदि वयं युद्धं कुर्मः चेत् तत्र बहूनां हननं भवेत्, सर्वत्र मारणं भवेत्। मया किं तत्र पापं प्राप्स्यामि अहं, नरकाय एव भविष्यति एतत् सर्वम्। अतः अहं युद्धं त्यक्त्वा अहं भिक्षाटनेन जीवितुम् इच्छामि। भिक्षाटनम् एव श्रेयम् इति, भिक्षाटनमेव श्रेयः इति सः उक्तवान् खलु। श्रेयः इति नपुंसकलिङ्गशब्दः, भिक्षाटनं श्रेयः इति अर्जुनेन उक्तमासीत्। अतः श्रीकृष्णेन किं वक्तव्यम्? श्रीकृष्णेन धर्मविषये एव वक्तव्यं खलु। श्रीकृष्णः सन्न्यासः एवं भवति इत्यादिकं वदति चेत् प्रश्नः अन्यः, समाधानम् अन्यत् भवेत् खलु। प्रश्नानुरूपमेव प्रतिवचनं भवितव्यम्। एवम् अस्मिन् अध्याये के विशेषाः सन्ति, के विषयाः सन्ति इति वयं पश्यामः चेत् पूर्वाध्यायेषु ये विषयाः उक्तान् तेषां सर्वेषां सङ्ग्रहेण स्वीकृत्य एतावत्पर्यन्तं अर्जुनः अपि श्रुतवान्। अर्जुनः इदानीं कुत्र अस्ति? युद्धभूमौ अस्ति। युद्धभूमौ अस्ति। कदा अयं संवादः आरब्धः? प्रायः प्रभाते एव 6 सर्वे जनाः किं तत्र पूर्वस्मिन् काले सर्वे जनाः सन्ध्यावन्दनं कुर्वन्ति स्म खलु। सर्वे जनाः सन्ध्यावन्दनं समाप्य प्रायः 6 प्रातःकाले 6 तत्र युद्धाय ते सर्वे तत्र आगत्य उपस्थिताः। अर्जुनस्य मनसि शङ्का जाता। इदानीं प्रायः घण्टाद्वयं वा सार्धघण्टा वा जातः। एतावत्पर्यन्तं 17 अध्यायेषु ये विषयाः उक्ताः ते विषयाः सर्वे अपि यदि वयं एतावत्पर्यन्तं पठिष्यामः चेत्, भगवद्गीतायाः पारायणं कर्तुम् इच्छामः चेत् घण्टाद्वयम् अथवा घण्टाद्वयस्य किञ्चित् अधिकं भवेत्। 17 अध्यायपर्यन्तं प्रायः घण्टाद्वयं भवेत्। शनैः अपि अर्जुनः, श्रीकृष्णः वदति चेदपि, शनैः वदति चेदपि स्लोलि इति
मन्दगत्या एव श्रीकृष्णः वदति चेदपि घण्टाद्वयम् अलमस्ति। अतः घण्टाद्वयात् अर्जुनः शृण्वन् आसीत्, शृण्वन् अस्ति, अथवा शृण्वन् अस्ति, श्रीकृष्णः किं किं वदति इति शृण्वन् अस्ति। घण्टाद्वये अनेके विषयाः उक्ताः। इदानीम् अर्जुनस्य मनसि काचित् शङ्का जाता। एतावत्पर्यन्तम् अर्जुनः किं किं श्रुतवान्, कर्मयोगविषये श्रुतवान्, साङ्ख्ययोग इत्युक्ते ज्ञानविषये श्रुतवान्, अनन्तरं च बहुविधाः यज्ञाः सन्ति इति श्रुतवान्, अनन्तरं च विद्वत्सन्न्यासः, विविदिषासन्न्यासः इति सन्न्यासे अपि भागद्वयं श्रुतवान्, अनन्तरं च यं सन्न्यासमिति प्राहुः योगं तं विद्धि पाण्डव इति सन्न्यासः योगः इति द्वयोः अपि एकस्मिन् द्वावपि एकस्मिन् मार्गे एव गच्छतः। अत एव गौणसन्न्यासः, योगः अपि गौणसन्न्यासः इति योगस्यापि कीर्तनं कृतं। योगस्यापि कीर्तनम् इत्युक्ते कर्मयोगः अत्यन्तं तव कृते कर्मयोगः एव उत्तमः इति तत्र श्रीकृष्णस्य उद्देशः। तव कृते यदा प्रायः उदाहरणतया यदा कश्चित् रोगी वैद्यकं प्रति गच्छति, वैद्यः तस्य स्थितिं परीक्ष्य, वैद्यः किं करोति, तस्य स्थितिं परीक्ष्य यत् औषधम् उपयुक्तं भवति तत् औषधं तस्मै ददाति खलु। एवमेव अर्जुनाय अपि अर्जुनस्य स्थितिः कुत्र अस्ति? अर्जुनः ज्ञानी वा? अर्जुनः ज्ञानी भवति चेत् ज्ञानी ज्ञानी सर्वाणि कर्माणि सन्न्यसितुं शक्नोति। ज्ञानी इत्युक्ते आत्मज्ञानी, ब्रह्मज्ञानी। ब्रह्मज्ञानानन्तरं सर्वत्र ब्रह्मदृष्टिरेव भवति तस्य। अतः सर्वाणि कर्माण्यपि संत्यजति, सर्वाणि कर्माणि संत्यजति, अथवा कर्माणि करोति अपि। उदाहरणानि अपि दत्तानि। उदाहरणतया जनकः आसीत् खलु, जनकः इति राजा अस्ति। जनकः किं? जनकः अपि ज्ञानी राजा, जनकः ज्ञानी। तस्य श्लोकः अपि वयं शृणुमः। किं? कृष्णो भोगी शुकस्त्यागी किं नृपौ जनकराघवौ इति। जनकः राघवश्च अर्थात् रामः नृपौ राज्यपालनं कृतवन्तः, ज्ञानिनः राज्यपालनं कृतवन्तः प्रारब्धकर्मवशात्। प्रारब्ध इत्युक्ते नेगेटिव् कानोटेशन् न स्वीकर्तव्यं। प्रारब्धम् इत्युक्ते तेषाम् एवं कर्म आसीत्, एवं कर्म अस्ति इति कारणात् ते क्षत्रियजन्म प्राप्ताः, परन्तु ज्ञानिनः। अनन्तरं च ते पुनः जन्म न प्राप्नुवन्ति इत्येव। ज्ञानिनः एव ज्ञानिकर्म इत्युक्ते अकर्म इत्यपि उक्तं खलु, ज्ञातम् अस्माभिः। ज्ञानिकर्म अकर्म इत्युक्ते किं? ज्ञानी कथं कर्म करोति? कर्तृत्वभावनां विना कर्म करोति। अहं कर्ता इति भावना तस्य मनसि नास्ति। अहम् इत्युक्ते अहं ब्रह्मास्मि इति भावनया एव सः वर्तते। अतः अहं कर्ता इति भावना न वर्तते। एतेषां कर्मणाम् अहं कर्ता इति भावना तस्य न वर्तते। अतः ज्ञानिकर्म इत्युक्ते अकर्म एव भवति। अकर्म इत्युक्ते फलं न ददाति, न बध्नाति। वयं सर्वे कर्माणि कुर्मः, कर्माणि किं कुर्वन्ति? कर्माणि अस्मान् बध्नन्ति, कर्माणि अस्मान् बध्नन्ति। बध्नन्ति केन रूपेण बध्नन्ति? पुनः जन्मदानेन, पुनः जन्म प्राप्नुमः इति, पुनर्जन्म प्रापकत्वेन अस्मान् बध्नन्ति कर्माणि। परन्तु ज्ञानिकर्म कीदृशमस्ति? ज्ञानिकर्म इत्युक्ते बन्धनं न भवति, ज्ञानिकर्म बन्धनं भवति। एवमेव विविदिषा सन्न्यासः इत्यपि दृष्टः अस्माभिः। विविदिषा इत्युक्ते किं? वेत्तुम् इच्छा विविदिषा। किं वेत्तुम्? ज्ञानं, ब्रह्मज्ञानं वेत्तुम् अथवा आत्मज्ञानं वेत्तुम्। कश्चित् जिज्ञासुः अस्ति, जिज्ञासुना किं करणीयं? जिज्ञासुना वैराग्यः अभ्यसनीयः, वैराग्यः एकत्र अभ्यासनीयः, ज्ञानमपि, ज्ञानाभ्यासः वैराग्याभ्यासः द्वयोः अपि युगपत् करणीयं भवति। अनन्तरं ज्ञानप्राप्त्यनन्तरं सः कर्माणि करोति वा न वा, कर्मत्यागः, सम्पूर्णरीत्या कर्मत्यागः भवति, कर्मणां त्यागः भवति। विविदिषा सन्न्यासी अपि किं करोति? ज्ञानार्थं कर्माणि संत्यजति। ज्ञानार्थं कर्माणि संत्यज्य योगाभ्यासे, आत्मसंयमयोगे सः व्यापृतो भवति। आत्मसंयमयोगः, ध्यानाभ्यासः इत्यादि वयं पञ्चमाध्याये अनन्तरं च षष्ठाध्याये दृष्टवन्तः खलु। एवं सः ज्ञानाभ्यासे व्यापृतो भवति। व्यापृतः इत्युक्ते एङ्गेज्ड्, व्यापृतो भवति ज्ञानाभ्यासे। एवमेव वैराग्याभ्यासे व्यापृतो भवति। कर्माणि सर्वाण्यपि संत्यज।
ज्ञानी इत्युक्ते ज्ञानानन्तरं कर्माणि सन्त्यजति। ज्ञानप्राप्ति ज्ञानप्राप्त्यर्थं कश्चित् सन्यासाश्रमं स्वीकरोति। कश्चित् सन्यासाश्रमं स्वीकृत्य सः कर्माणि त्यजति। परन्तु किं भवति, ज्ञानप्राप्तिः भवेद्वा न वा वयं वक्तुं न शक्नुमः। सः वैराग्यं प्राप्नोति वा न भवेत् वा इति न वक्तुं शक्नुमः। कर्माणि अपि त्यक्तवान्, अतः पतनस्य अवकाशः अस्ति इति अस्माभिः दृष्टमासीत्। विविदिषा सन्यासः इत्युक्ते स्लैट्लि डेञ्जरस् प्रिडिकमेण्ट् इति अस्माभिः दृष्टमासीत्। पतनस्य आशङ्का वर्तते। परन्तु ज्ञानी कर्माणि त्यजेत् त्यजेत् कर्माणि त्यजेत् अथवा कुर्यात्, तस्य किमपि तत्र हानिः नास्ति, न कापि हानिः। परन्तु विविदिषा सन्यासी कश्चित् भवति। आधुनिककाले अपि बहून् जनान् वयं पश्यामः। विविदिषा सन्यासिनः युवानः किं कुर्वन्ति, ते ज्ञानिनः वा न वा इति न वक्तुं शक्नुमः। पतनावकाशः वर्तते एव। परन्तु अस्माकं सर्वेषामपि, अस्मादृशानां सर्वेषामपि सेफ् सिचुवेशन् का इत्युक्ते, उत्तमा स्थितिः का इत्युक्ते कर्मयोगः इति श्रीकृष्णेन उक्तमस्ति। कर्मयोगः इत्युक्ते कर्माणि करोतु, परन्तु फलत्यागं करोतु इति। कर्मणां त्यागे कर्मणां न्यासः इत्युक्ते कर्माणां सम्पूर्णतया त्यागः। तत्र तत्र कर्मफलत्यागः कर्मयोगविषये, कर्मणामेव सर्वेषां कर्मणां त्यागः ज्ञानिनां विषये इत्येवमस्ति खलु। तत्र त्यागः इति सामान्यशब्दः वर्तते। त्यागः इति सामान्यं वर्तते, तत्रापि त्यागः वर्तते। कर्मणां त्यागः, अत्र कर्मयोगे कर्मफलस्य त्यागः इति। अत एव कुत्र तत्र तत्र कर्मयोगस्य स्तुतिः अपि आसीत्, गौणसन्न्यासः इति। कर्मयोगस्य स्तुतिः इत्युक्ते जस्ट टू एन्करेज, टू पैट यू ऑन द बैक। कर्मयोगस्य स्तुतिः आसीत्। एवम् एतावत्पर्यन्तं वयं दृष्टवन्तः। अनन्तरं च इदानीं कृष्णेन किं वक्तव्यं? कृष्णेन अर्जुनस्य प्रश्नस्य समाधानं वक्तव्यम्। अर्जुनस्य शङ्का आसीत्, शङ्का निवारणीया, शङ्कायाः परिहारः करणीयः। तदेव इदानीं दृश्यते। अर्जुनस्य शङ्का एवमासीत्, मया अहं तु युद्धं विरम्य युद्धात् विरम्य किं सन्यासं स्वीकर्तुम् इच्छामि, अथवा भिक्षाटनं कर्तुम् इच्छामि, ब्राह्मण जीवनं यापितुम् इच्छामि इति अर्जुनस्य शङ्का। परन्तु शास्त्राणाम् अनुमतिः वर्तते वा न वा इति तस्य मनसि शङ्का अस्ति। शास्त्राणां विषये कः इदानीम् उपदेष्टा? श्रीकृष्णः एव उपदेष्टा। श्रीकृष्णः तस्य पुरतः अस्ति, जगद्गुरुः। अत एव उत्तमं गुरुं प्राप्तवान्। अतः एव श्रीकृष्णं पृच्छति, किं मया करणीयं? शिष्यस्तेऽहं, शाधि मां त्वां प्रपन्नम् इत्येवम् उक्तवान् खलु। एवं मम धर्मं त्यक्तुं शक्नोमि वा न वा इति श्रीकृष्णस्य प्रश्नः, अर्जुनस्य प्रश्नः। अतः श्रीकृष्णेन किं करणीयं? श्रीकृष्णः किं करोति अत्र? धर्मस्य स्वरूपं संक्षेपेण घण्टाद्वयाभ्यन्तरे एव वदति। कर्मस्य किं स्वरूपं वक्तुं प्रायः महान् समयः अपेक्षते। परन्तु श्रीकृष्णः किं जगद्गुरुः इति कारणेन घण्टाद्वये एव संक्षेपेण धर्मस्वरूपं वदति। धर्मस्वरूपं नाम किं? वेदे धर्मद्वयं वर्तते खलु। वेदेषु प्रवृत्तिधर्मः अपि उक्तः, निवृत्तिधर्मः अपि उक्तः। सर्वे जनाः, यदि लोके सर्वे जनाः सन्यासिनः भवेयुः चेत् लोकव्यवहारः कथं भवेत्? लोकः नश्येत्। अत एव सर्वे जनाः सन्यासाय न अधिकृताः। बहवः जनाः तत्र बहुभिः जनैः लोके व्यवहर्तव्यं, लोकव्यवहारः करणीयः। अत एव सर्वेषां परन्तु मोक्षमार्गे अपि ते अपि स्थिताः भवन्ति। मोक्षमार्गे स्थित्वा अपि कर्माणि कुर्वन्ति। एवं करणीयं चेत् एवं भवितव्यं चेत् किं करणीयं? तदानीं कर्मयोगः आचरणीयः इति। एवमेव श्रीकृष्णः सम्पूर्ण धर्मस्य स्वरूपं संक्षेपेण वर्णयति। अनन्तरं च तव स्थितिः कीदृशी इति वक्तव्यं खलु। तव स्थितिः एतावत्पर्यन्तं त्वं ज्ञानं न प्राप्तवान्, आत्मज्ञानं न प्राप्तवान्। त्वं तु न विविदिषा अस्ति। विविदिषा इत्युक्ते ज्ञानं प्राप्तुम् इच्छा, वेदितुं। विविदिषा सन्न्यासस्यापि
तव अधिकारः नास्ति। तव अधिकारः कुत्र अस्ति? त्वं क्षत्रियः। क्षत्रियस्य सन्न्यासाश्रमः नास्ति। सन्न्यासाश्रमः अपि एकस्य ब्राह्मणस्य एव अधिकारः वर्तते सन्न्यासाश्रमे। अन्येषाम् आश्रम पूर्वस्मिन् काले, इदानीं सर्वे जनाः सन्ति, परन्तु पूर्वस्मिन् काले सन्न्यासः इत्युक्ते ब्राह्मणानां कृते एव आसीत्। अतः श्रीकृष्णः किं वदति? सन्न्यासाय त्वम् अनर्हः, अर्थात् त्वं न अधिकृतः। त्वया कर्मैव करणीयम्। कथं करणीयम्? तव पापभयः वर्तते, तव मनसि पापभयः वर्तते। अतः किं करणीयं त्वया? पापभयात् निवृत्तिः कथं भवेत् इत्युक्ते त्वं कर्मयोगदृष्ट्या कर्म कुरु। कर्मयोगदृष्ट्या कर्म करोति चेत् फलं त्वां न बध्नाति इति श्रीकृष्णः तत्र समासेन वदति, संक्षेपेण वदति। अत्र अस्मिन् अध्याये अपि अनेके विषयाः सन्ति। पूर्वस्मिन् अध्याये श्रद्धात्रय विभागयोगः इति अध्यायः खलु। तत्रापि सत्त्व रजस्तमो गुणानां प्रभावेण अस्माकं अनेकेषु कर्मसु कथम् अस्माकं प्रवृत्तिः भवति इति श्रीकृष्णेन वर्णितमासीत् खलु। इदानीं सन्न्यासविषये अर्जुनस्य प्रश्नः भवति। प्रथमः श्लोकः एव अर्जुनस्य प्रश्नः सन्न्यासविषये। सन्न्यासस्य तत्त्वमहं ज्ञातुमिच्छामि इति प्रश्नः वर्तते। अतः सन्न्यासः कीदृशः इति सन्न्यासस्यापि त्रैविध्यं वर्णयति। एवमेव इदानीं वयम् अत्र शङ्कराचार्याणां भाष्यम् अवतारिकां पश्यामः चेत् शङ्कराचार्याः वदन्ति सर्वस्य गीताशास्त्रस्य अर्थः उपसंहृत्य, सर्वस्य गीताशास्त्रस्य अर्थम् उपसंहृत्य सर्वः वेदार्थो वक्तव्यः इति निश्चित्य इति लिखन्ति एते शङ्कराचार्याः। सर्वस्य गीताशास्त्रस्य संक्षेपरूपेण अत्र अर्थः वर्तते। न केवलं गीताशास्त्रस्य अपि तु समस्तस्य वेदानां समस्तानां वेदानामपि अर्थः अत्र वर्तते इति। सर्वश्च वेदार्थो वक्तव्यः, सर्वः वेदार्थः अत्र वक्तव्यः इति निश्चित्य श्रीकृष्णः एवं वदति इति अयम् अध्यायः आरभ्यते इति शङ्कराचार्याणां वाक्यं वर्तते अवतारिकायाम्। एवं इदानीं चर्चा कस्मिन् विषये इत्युक्ते सन्न्यासः योगः, कर्मयोगः इत्यस्मिन् विषये अत्र विषयः। अस्मादृशानाम् इदानीन्तनकाले सन्न्यासिनः अपि न सन्ति, कर्मयोगिनः अपि न सन्ति। अत्यन्तं विरलाः सन्ति। केचन सन्न्यासिनः सन्ति, यद्यपि महान्तः उत्तमाः सन्ति, परन्तु अत्यन्तं विरलाः एव। कर्मयोगिनः कुत्र सन्ति वयं न पश्यामः। कर्मयोगिनः प्रायः ते अपि केचन जनाः सन्ति, भवेयुः इति चिन्तनीयम्। परन्तु अनेके जनाः कर्मठाः एव। कर्मठाः इत्युक्ते कर्मसु निष्ठाः। मया एतत् प्राप्तव्यम्, एतत् प्राप्तव्यम्, एतत् प्राप्तव्यम्। अत एव सर्वदेवालयानां वृद्धिः सर्वदा दृश्यते। देवालयः यत्र यत्र पश्यामः तत्र तत्र नूतनतया देवालयाः आगच्छन्ति। नूतनतया अस्माकम् अर्चकाः किं व्रतान् निर्मान्ति। नूतन नवीन पूजाः ते निर्मान्ति अर्चकाः। एवं भवति। वयं धनमपि दद्मः देवालयेषु, धनं दद्मः, अस्माकं धनं सर्वकारः किं करोति? अस्माकं धनं स्वीकृत्य म्लेच्छदेवालयानां कृते तत्र तेभ्यः दत्तं भवति अस्माकं धनम् इत्येवम् अस्माकं समाजे वर्तते। समाजे तु सन्न्यासिनः विरलाः एव दृश्यन्ते, योगिनश्च विरलाः दृश्यन्ते। परन्तु अस्मिन् अध्याये अस्माकं सन्देशः, अस्मादृशानां विषये सन्देशः कः इत्युक्ते यत्र यत्र वा भवान् कार्यं करोतु, किमपि कार्यं करोतु, कर्मयोगदृष्ट्या भवान् कर्तुं शक्नोषि इति वक्तुम्। इति अद्यत्वे सन्न्यासस्य किम् आवश्यकता नास्ति इति वा, कर्मयोगस्य आवश्यकता नास्ति वा इति श्रीकृष्णः न वदति। कर्मयोगस्य आवश्यकता सर्वदा वर्तते। सन्न्यासस्य आवश्यकता अपि सर्वदा वर्तते। सर्वेषु कालेषु सर्वेषु देशेषु सन्न्यासस्य आवश्यकता वर्तते, कर्मयोगस्य आवश्यकता वर्तते। वयं सर्वे अपि यत्र यत्र वा वयं स्थिताः, वयं अत्र भारतदेशे स्थिताः वा, अमेरिकादेशे स्थिताः वा, अन्यत्र स्थिताः वा, यत्र यत्र वयं स्थिताः तत्र तत्र कर्मयोगः अपेक्षितः एव। कर्मयोगः
आवश्यकः एव, कर्तुं शक्यते अपि, कर्मयोगः कर्तुं शक्यते। एवं अस्माभिः अयम् अध्यायः द्रष्टव्यः अनेन रूपेण। इदानीम् अत्र अध्यायस्य निर्माणं पश्यामः चेत्, अध्यायस्य निर्माणम् इत्युक्ते स्ट्रक्चर् इति अध्याय आरम्भे एकादशश्लोकेषु आरम्भे एकादशश्लोकेषु अर्जुनस्य प्रश्नः एक एव प्रश्नः भवति। प्रथमश्लोके एव अर्जुनस्य प्रश्नः, अनन्तरं दशश्लोकेषु श्रीकृष्णस्य समाधानं। कस्मिन् विषये? सन्न्यासः त्यागः इत्यस्मिन् विषये। सन्न्यासः त्यागः। अर्जुनस्य शङ्का कथमासीत्, कथम् उत्पन्ना इत्युक्ते, अर्जुनस्य अपि उत्तमश्रोता एव। अर्जुनस्य न तु मन्दश्रोता, परन्तु उत्तमश्रोता एव। सन्न्यासविषये बहु विषयाः तत्र उक्ताः पूर्वाध्यायेषु। सन्न्यासविषये कर्मसन्न्यासविषये उक्तं, कर्मफलसन्न्यासविषये युक्तं। एवमेव यं सन्न्यासमिति प्राहुः तं योगं विद्धि पाण्डव इति सन्न्यासः एव योगः इत्यपि उक्तं। तत्र तत्र त्यागः इति शब्दः अपि उक्तः। कुत्र त्यागशब्दः यदि वयं पश्यामः चेत्, अग्रे गच्छामः। एनिवे अग्रे गच्छामः। त्यागः इति शब्दः अपि तत्र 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 प्रयुक्तः। अत एव त्यागः, उभयत्र त्यागः वर्तते। कर्म सन्यासे अपि त्यागः वर्तते, सर्वेषां कर्मणां त्यागः। तत्र सन्यासः इत्युक्ते सम्पूर्वकः न्यासशब्दः त्यागार्थः इति अत्र व्याख्याकारः लिखितवन्तः। सम्पूर्वकः न्यासशब्दः, सन्यास इति शब्दे सम् प्लस् न्यासः खलु। सम् प्लस् न्यासः, सत् प्लस् न्यासः इति न, सम् प्लस् न्यासः सन्न्यासः। सम्पूर्वकन्यासशब्दस्य त्यागार्थः भवान् लेखितुं शक्नोति। सम्पूर्वकः न्यासशब्दः त्यागार्थः इति, न तु निक्षेपार्थः इत्यपि। न तु निक्षेपार्थः। सामान्यतया न्यासशब्दस्य अर्थः कः? निक्षेपः। कुत्रचित् अहं न्यासरूपेण किमपि एकत्र स्थापयामि। बैंक मध्ये वा, मम मित्रस्य गृहे वा, अन्यस्य गृहे अहं किमपि स्थापयामि न्यासरूपेण। न्यासः इत्युक्ते तत्र कीप इट फॉर सेफ कस्टडी इति रूपेण न्यासः, निक्षेपः इति। परन्तु अत्र सम्पूर्वकः यदा सम् इति उपसर्गः भवति तदानीं संन्यासः इति शब्दस्य, सन्न्यासशब्दस्य न निक्षेपार्थः अपि तु त्यागार्थः इति अत्र विषयः। अतः त्यागः इति सन्न्यासशब्दे अपि त्यागः वर्तते। कर्मफलत्यागं वदति वा, कर्मणामेव त्यागं वदति वा इति अर्जुनस्य शङ्का। यदि कर्मणामेव त्यागः शक्यते चेत् अर्जुनः अत्यन्तं हर्षितो भवेत्। अत्यन्तं हर्षितो भवेत्। इदानीं मया युद्धं न करणीयम्, अहं तूष्णीं ब्राह्मणधर्ममाश्रित्य अहं जीविष्यामि इति। परन्तु श्रीकृष्णः एवं न वदति, त्वया एवं न कर्तुं शक्यते इत्येव श्रीकृष्णः स्पष्टीकरोति। अतः प्रथमश्लोकादारभ्य एकादशश्लोकपर्यन्तं तत्र सा त्यागः कः, सन्न्यासः कः इति अत्र विषयः। पुनः द्वादशश्लोकादारभ्य सप्तदशश्लोकपर्यन्तं कर्मयोगस्य प्रसक्तिः अस्ति। अर्जुनाय कर्मयोगः एव युक्तः इति सूचयितुम्। अर्जुनाय कर्मयोगः एव, न केवलम् अर्जुनाय, अस्माकं सर्वेषामपि प्रपञ्चे स्थितानां जनानां सर्वेषामपि कर्मयोगः एव युक्तः इति वक्तुं तत्र द्वादशश्लोकादारभ्य सप्तदशश्लोकपर्यन्तम्। अनन्तरम् अष्टादशश्लोकादारभ्य चत्वारिंशत् श्लोकपर्यन्तम्, 18 to 40, अष्टादशश्लोकादारभ्य 40 श्लोकपर्यन्तम् अनेके विषयाः उक्ताः। ज्ञानं कीदृशं भवति? ज्ञानम् इत्युक्ते न तु आत्मज्ञानम्, अत्र अस्माकं विषन्। ज्ञानशब्देन अस्माकं विषन् इति, अथवा अप्रोच् टु थिङ्ग्स् इति वा। उदाहरणतया सात्विकं ज्ञानम् इति वदति। सात्विकं ज्ञानम् इत्युक्ते अत्र बहवः जनाः मम पुरतः सन्ति। बहूनां जनानां विभजनं कृत्वा त्वं तव जातिः एवं, तव जातिः एवं, तव जातिः एवम् इति विभजनं करोमि चेत् तत् रात्विकं ज्ञानं न भवति, तत् राजसं ज्ञानं भवति। परन्तु सर्वत्र एकमेव विषयं पश्यामि चेत् अविभक्तं विभक्तेषु सर्वभूतेषु अहं ब्रह्म सर्वाणि भूतानि अहं ब्रह्मरूपेण पश्यामि चेत् तत् सात्विकं ज्ञानं भवति। अविभक्तं विभक्तेषु यद्यपि अनेके विषयाः सन्ति,
अत एव अस्माकं धर्मे अपि वयं किं वदामः, भिन्नत्वे एकत्वम् इति शब्दः वर्तते। आन्ध्रदेशे भिन्नत्वे एकत्वम् इति एकः प्रयोगः वर्तते। यूनिटी इन् डैवर्सिटी इत्यपि आङ्ग्लभाषायां वयं वदामः। यूनिटी इन् डैवर्सिटी इति कुतः आगतः? भगवद्गीतायाः एव आगतः। भगवद्गीता ग्रन्थादेव तत् वाक्यमागतं, यूनिटी इन् डैवर्सिटी इति। यूनिटी इन् डैवर्सिटी, दट् इस् सात्विकं ज्ञानं, सात्विक विजन् इति वक्तुं शक्नुमः। एवं ज्ञानस्य त्रैविध्यम्, एवमेव बुद्धेः त्रैविध्यं। सात्विकी बुद्धिः, राजसी बुद्धिः, तामसी बुद्धिः इति बुद्धेः त्रैविध्यम्। धृति इत्युक्ते डिटर्मिनेशन्, डिटर्मिनेशन् तत्रापि त्रैविध्यं, राजसी धृतिः, तामसी धृतिः इत्येवम्। अनन्तरं च सुखस्य त्रैविध्यं। सुखं त्रैविध्यं कथं भवति इत्युक्ते, प्रारम्भे किञ्चित् क्लेशाय भवति। उदाहरणतया संस्कृताभ्यासः वा किमपि वा अन्यत् किमपि वा, संस्कृताभ्यासः आरम्भे अत्यन्तं क्लेशाय भवति। परन्तु यदा यदा वयं ग्रन्थान् पठामः तदानीं संस्कृतभाषा भाषणे विषये क्लेशः भवेदेव, परन्तु अनेकान् विषयान् ज्ञात्वा तत्र अत्यन्तं सुखमनुभवामः। यदा वयं महाभारतादिग्रन्थान् पठामः, रामायणादिग्रन्थान् पठामः, तत्र वाल्मीकेः वाक्यानि पश्यामः अथवा व्यासस्य वाक्यानि पश्यामः, तदानीं महान्तम् आनन्दम् अनुभवामः। अस्माकं भाषणं वा अध्यापनं वा तत्र स्पष्टता भवेत् वा न वा इति न वक्तुं शक्यते, न प्रतिज्ञां कर्तुं शक्यते, परन्तु अस्माकम् आनन्दविषये, सुखस्य विषये न कापि शङ्का अस्ति। यदा अहं रामायणवाक्यानि पठामि अथवा शान्तिपर्वम् इत्यादि अध्याय इत्यादि ग्रन्थान् पठामि, तदानीं महान्तम् आनन्दम् अनुभवामि, तत्र शङ्का नास्ति। एवं सुखस्य त्रैविध्यम्। आरम्भे क्लेशः भवति, परन्तु अनन्तरं परिणामे सुखं भवति। तत् सात्विकं सुखमिति। राजसं तामसम् इति तद्विपरीतं भवति। एवम् अनेके विषयाः तत्र त्रैविध्यम्, अनेकेषां त्रैविध्यं तत्र दृष्टं। त्रैविध्यं कस्मात् कारणात् इत्युक्ते सत्त्व रजस्तमो गुणानां कारणात् इति। अनन्तरं 41 एकचत्वारिंशत् आरभ्य चतुश्चत्वारिंशत् चतुश्चत्वारिंशत् पर्यन्तं किं भवति? पुनः वर्णानां प्रश्नावः। वर्णानाम् इत्युक्ते ब्राह्मणक्षत्रिय आदीनां प्रस्तावः। कस्मात् कारणात् वर्णानां प्रस्तावः इत्युक्ते, पुनः पुनः श्रीकृष्णः वदति, त्वं क्षत्रियः, तव धर्मः एवं। प्रथमं चतुर्थाध्याये अपि तत्र चातुर्वर्ण्यं मया सृष्टम् इति सूक्ष्मरूपेण उक्तं, परन्तु ब्राह्मणानां कः धर्मः, क्षत्रियाणां कः धर्मः इति विशिष्य अथवा विस्तरेण न उक्तम्। इदानीं क्षत्रियस्य धर्मः कः इति उक्तं। कस्मात् कारणात् इत्युक्ते, अर्जुनाय वक्तुं, त्वया एतत् करणीयम् इति। तव किं सन्यासे अधिकारः नास्ति, भिक्षाटने अधिकारः नास्ति इति वक्तुम्। एवं एकचत्वारिंशत् श्लोकादारभ्य चतुश्चत्वारिंशत् श्लोकपर्यन्तम् एवं त्वया स्वधर्मः अनुष्ठेयः इति वक्तुम्। अनन्तरं किं, स्वधर्मः कः इति प्रश्नः वर्तते। स्वधर्मः कः इति प्रश्नः प्रश्नम् उत्पाद्य पञ्चचत्वारिंशत् श्लोकादारभ्य 8 श्लोकपर्यन्तं 48 पर्यन्तं 45 to 48 किं स्वधर्मस्य स्वरूपं। स्वधर्मः नाम कः? स्वधर्मः अथवा स्वकर्मणा तमभ्यर्च्य इति वाक्यं वर्तते अत्र। स्वकर्मणा तमभ्यर्च्य सिद्धिं विन्दति मानवः। स्वकर्म इत्युक्ते किं? स्वभावरूपं कर्म। स्वभावः इत्युक्ते सत्त्वरजस्तमोगुणानां प्रभावेन यः भावः उत्पद्यते, पर्सनालिटी उत्पद्यते, तदेव स्वभावः इति। एवं स्वभावनियतं कर्म, गुणानाम् अनुसारेण एव तत् भवति। अनन्तरं च 49 आरभ्य 56 पर्यन्तं किम्? आत्मज्ञानिलक्षणानि वदन्ति श्रीकृष्णः वदति।
आत्मज्ञानी लक्षणानि कस्मात् कारणात् आत्मज्ञानी इत्युक्ते एवं भवितव्यं महाशय तव त्वया एतत् कर्तुं न शक्यते इति आत्मज्ञानी इत्युक्ते एवं भवति सर्वाणि कर्माणि सन्न्यस्य सर्वत्र सर्वत्र ब्रह्मभावे एव तिष्ठति एवं भवितुं तव शक्तिः नास्ति इदानीं तव शक्तिः नास्ति अग्रे भविष्यति वा न वा इति न जानीमः परन्तु इदानीं नास्ति इति वक्तुं तस्य स्वरूपं किं तत्र आत्मज्ञानी लक्षणानि वदति त्वं तु आत्मज्ञानं न प्राप्तवान् तां स्थितिं त्वं न प्राप्तवान् इति सूचयितुं ज्ञानी कर्माणि कर्तुं शक्नोति त्यक्तुमपि शक्नोति परन्तु त्वं कर्तुमेव शक्नोषि कर्मफलं त्यक्तुं शक्नोषि परन्तु कर्माणि त्यक्तुं न शक्नोषि इति वक्तुम् अयं किं अत्र श्लोकसप्तकम् एवम् अनन्तरं सप्तषष्टि सप्तपञ्चाशत् श्लोकादारभ्य 57 आरभ्य षट्षष्टितमश्लोकपर्यन्तं 66 पर्यन्तं कर्मयोगः अनुष्ठेयः तव त्वया इति कर्मयोगः भक्तिसहितः आचरणीयः मनुष्यैः तव स्वभावः एव त्वां निर्दिशति यदि अहं वदामि चेत् न वदामि चेत् वा तव स्वभावः एव निर्दिशति तव स्वभावः एव त्वां प्रेरयेत् तव स्वभावः एव त्वां प्रेरयेत् स्वभावेन एव निर्दिष्टः त्वं युद्धं करिष्यसि यदि अहं मम वाक्यं शृणोति वा न वा तव स्वभावमेव तव स्वभाव एव निर्दिशति आदिशति त्वाम् इति वदति ईश्वरः सर्वभूतानां हृदये तिष्ठति सर्वभूतानि भ्रामयति इत्यपि सः वदति अनन्तरं षट्षष्टितमश्लोकः अपि अत्यन्तं मुख्यश्लोकः तत्र भाष्यम् अति विस्तरेण भाष्यम् अस्ति शङ्कराचार्याणां कस्मात् कारणात् इत्युक्ते समस्तः वेदार्थः तत्र संक्षेपेण वक्तव्यः खलु समस्तो वेदार्थः तत्र वक्तव्यः अत एव विस्तृतं भाष्यं तत्र दृश्यते सर्वधर्मान् परित्यज्य मामेकं शरणं व्रज इति श्लोकः वर्तते खलु अत्यन्तं प्रसिद्धः श्लोकः तत्र अनन्तरं किम् अनन्तरं गीताशास्त्रस्य प्रशंसा वर्तते कदा इत्युक्ते 67तमश्लोकादारभ्य 67 आरभ्य 73 पर्यन्तं 67 to 73 किं वर्तते गीताशास्त्रस्य प्रशंसा वर्तते एतत् शास्त्रम् अत्यन्तं गुह्यतमं शास्त्रं कस्मैचित् न वक्तव्यं यः श्रद्धाधानः भवति यः श्रद्धालुः भवति यः किम् अनसूयुः भवति यः तपस्वी भवति यः मुमुक्षुः भवति एवं भवति चेत् तस्मै वक्तव्यं न सर्वेभ्यः वक्तव्यम् इति अत्र विषयः अनन्तरं यः अध्येष्यति यः अध्ययनं करिष्यति यः अध्यापयति सोऽपि मुक्तिं प्राप्नोति इति वा सोऽपि किञ्चित् मुक्तिं प्राप्नोति इति न सोऽपि ज्ञानयज्ञेन मां प्रीणाति इति वदति श्रीकृष्णः मुक्तिं प्राप्नोति इति न उक्तवान् सर्वे गीताशास्त्रस्य अध्यापकाः मुक्तिं प्राप्नुयुः परन्तु श्रीकृष्णः एवं न वदति ज्ञानयज्ञेन मां प्रीणाति सः इति वदति यः अध्येष्यति अध्ययनं करिष्यति यः अध्यापयति अध्यापनकर्म अध्ययनकर्म द्वावपि ज्ञानयोगः इति श्रीकृष्णः वर्णयति परमात्मनः प्रीतिकरम् अत एव ज्ञानयोगः इति अनन्तरम् अर्जुनस्य अन्तिमवाक्यं किं 3सप्ततितमश्लोकः इत्युक्ते 73 नष्टो मोहः स्मृतिर्लब्धा इति वदति नष्टो मोहः मम मोहः एतावत्पर्यन्तं यः मोहः आसीत् स मोहः इदानीं नष्टः मम स्मृतिः लब्धा स्मृतिः इत्युक्ते मम स्वरूपं किम् इति मम ज्ञानं जातम् इदानीं तव वचनं करिष्ये वचनं तव इति वदति अनन्तरं संवादः तदानीं समाप्तः इदानीं 74तमश्लोकादारभ्य 74 इत्युक्ते 74 आरभ्य 78 पर्यन्तं कृष्णार्जुनयोः संवादम् अयं संवादः धृतराष्ट्र उवाच इत्येतदारभ्य किं सञ्जय उवाच इति यदा आरभ्यते सञ्जयः किं वदति कृष्णार्जुनयोः संवादमधिकृत्य धृतराष्ट्राय वदति खलु धृतराष्ट्रः इदानीं श्रोता अस्य संवादस्य धृतराष्ट्र एव श्रोता सञ्जयः व्यासप्रसादात् दृष्टवान् व्यासप्रसादात् अहमेतत् सर्वं श्रुतवान् अहमेतत् सर्वं दृष्टवान्
इति सञ्जयः वदति खलु। सञ्जयः सञ्जयस्य वाक्यानि चतुस्सप्तति 74 to 78 चतुस्सप्तति आरभ्य 8 पर्यन्तं सञ्जयस्य वाक्यानि गीताशास्त्रस्य प्रशंसा। अन्तिमवाक्ये सञ्जयः वदति किं यत्र योगेश्वरः कृष्णो यत्र पार्थो धनुर्धरः तत्र श्रीर्विजयो भूतिः इति ध्रुव नीतिर्मतिर्मम इति अर्जुन इति तत्र युद्धे किं भविष्यति युद्धे अन्ततो गत्वा किं भविष्यति इत्यपि सञ्जयः सूचयति। परन्तु तथापि धृतराष्ट्रस्य मनसि किमपि जागरणं न भवति। भवति सञ्जयः एवं वदति खलु, कदा एतत् सर्वं सर्वस्य संवादस्य तत्र कदा श्रावयति इत्युक्ते दशमदिने युद्धः महाभारतयुद्धः 18 दिनानि यावत् महाभारतयुद्धमासीत् खलु। दशमे दिने यदा भीष्मः तत्र युद्धभूमौ पतितः आसीत्, शरतल्पे पतितः आसीत्, पतितः अभवत्, तदानीं अर्जुनः न सञ्जयः धृतराष्ट्रम् एतत् सर्वं वदति। युद्ध प्रारम्भादारभ्य वद इति श्रीकृष्णः न धृतराष्ट्रः आदिशति खलु। तदानीं धृतराष्ट्रस्य आदेशानुसारं सञ्जयः सर्वं श्रावयति। अर्थात् दशमदिनानन्तरं दशमदिनस्य रात्रे वा कदाचित् श्रावयति। इदानीम् एतत् उक्तं वदति किं यत्र योगेश्वरः कृष्णो यत्र पार्थो धनुर्धरः तत्र श्रीर्विजयो भूतिः ध्रुवा नीतिः पतिर्मम इति सञ्जयः स्पष्टतया वदति। तथापि धृतराष्ट्रः युद्धात् विरमितुं न इच्छति। एवं धृतराष्ट्रस्य स्थितिः अस्ति। एवम् अत्र अध्यायस्य समाप्तिः भवति। इदानीं समयः जातः। अग्रिमकक्षायां वयम् अध्यायस्य प्रथमश्लोकम् अग्रिमकक्षायां द्रक्ष्यामः। अत्र कश्चित् प्रश्नः वर्तते वा? धन्यवादः आचार्य। प्रश्नः नास्ति आचार्य। तर्हि विरमामः। हरिः ओम् तत्सत्।